ಮುಂಚಿತವಾಗಿ ಮಂತ್ರಾಲಯ ಗ್ರಾಮದೇವತೆಗೆ ಮಂಚಾಲಮ್ಮ ದೇವಿಗೆ ಮಂತ್ರಾಲಯದಿಂದನೇ ವಸ್ತ್ರ ಬಂದಿದೆ. ಆ ವಸ್ತ್ರ ಸಮರ್ಪಣ ಸೇವಾ ಅಲ್ಲಿ ಮಂಚಾಲಮ್ಮ ದೇವಿಗೆ ಉಡಿ ತುಂಬ್ತಾರೆ. ಆ ಉಡಿ ತುಂಬಿದ ಕೂಡಲೇ ಎಲ್ಲರೂ ಎದ್ದು ನಿಂದಿರಬೇಕು. ಮಹಾಮಂಗಳಾರತಿ, ಆಮೇಲೆ ಮಂತ್ರಪುಷ್ಪ, ಮಹಾಪ್ರಸಾದ, ತೀರ್ಥ ಮಹಾಪ್ರಸಾದ. ಓಂ ಜಾತವೇದಸೇ ಸುನವಾಮಸು ಮಮ ರಾತಿ ಯದೋ ನಿದಹಾತಿ ವೇದಃ ಸ ನಃ ಪರಶದತಿ ದುರ್ಗಾಣಿ ವಿಶ್ವಾನಾವೇ ವಸಿಂಧುಂದುರಿದಾತ್ಯಗ್ನಿ ತಾಮಗ್ನಿವರ್ಣಾನ್ ತಪಸಾ ಜ್ವಲಂತೀಂ ವೈರೋಚನಿ ಕರ್ಮಫಲೇಷು ದುಷ್ಟಾ ದುರ್ಗಾಂ ದೇವಿ ಶರಣಮಹಂ ಪ್ರಪದ್ಯೆ ಸುಧರ ನಮಃ. ಅಗ್ನೇ ತ್ವಂ ವಾರಯಾನವ್ಯೋ ಅಸ್ಮ ಸ್ವಸ್ತಿಭಿರತಿ ದುರ್ಗಾಣಿ ವಿಶ್ವಾ पूश्च पृथिवी बहुला न उर्वी भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवे सिन्धुन्ननावादुरिताति पर्षि अग्ने अत्रिवन्नमसा गृणानो अस्माकं बोध्यविदातनूनः पृतनाजितगुं सहमान उग्रमुग्रेगं होमेम परमः सदस्तात् स नः पर्षदति दुर्गाणि विश्व क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सना च होत नव्यश्च सत्सि स्वां चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमाय जस्व गोभिर्जुष्टमयुजो निषिक्तं तवेहेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। या सा पद्मासनस्था विपुलकटितटे पद्मपत्रायताक्षे गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीयां लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भै नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मीर्सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेह्माभ्यां जलिश् ॐ साङ्ग्रहिण्येश्च यजते इमां जनतागुं सङ्गृह्णानीति द्वादशारत्ने रचना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ग्वै मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रर्मा एतत्कर्म यदश्वमेधसमृद्धैः ॐ हिरण्यपात्रं मदोः पूर्णं दधाति मधुव्योऽसानीति एकता ब्रह्मण उपहरति एकदैव यजमान आयुस्तेजो ददाति। ॐ आशास्तेयं यजमानोऽसौ आयुराशास्ते सुप्रजास्त्वमाशास्ते स जातवनश्यामाशास्ते उत्तरान् देव यज्ञामाशास्ते भूयो हविष्करणमाशास्ते दिव्यं धामाशास्ते विश्वं प्रियमाशास्ते। यदनेन हविषाशास्ते तदश्चात् तदृद्यात् तदस्मै देवारासन्तां तदग्निर्देवो देवेभ्यो वनते वयमग्नेर्मानुषाः इष्टं च वीतं च उभे च नो द्यावा पृथिवी अगुंहसस्पातम् इह गतिर्वामस्येदं च नमो देवेभ्यः। यत्पादकञ्जर्जसा परिभूषिताङ्गा यत्पादपद्ममधुपाजितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाच तद्दर्शनं दुरितकाननधावभूतं सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोत्था सुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याद्भयापः ज्ञानभक्तिसुपुत्रार्यो यशस्वी पुण्यवर्धनः प्रतिवादिजस्वान्ता भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दयादाक्षिण्यवैराग्य वाक्पाटवमुखाङ्गितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्ति संशयापस्मृतिक्षयाः तन्द्राकम्पवचकौण्ठ्या मुखाये चेन्द्रियोद्भव दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भाविता नित्यम् इष्टार्थासुर्न संशयः हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित् इति कालत्रये नित्यं प्रार्थनां यः करोति सः इहामुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्य महिमा लोके राघवेन्द्रो महायशः श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवतु सदा नगः सर्वयात्राफलावाप्तै यथा शक्तिप्रदक्षिणं करोमि तव सिद्धस्य वृन्दावनगतं जलं शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थसिद्ध्यर्थं नमस्कारं करोम्यहं तव सङ्कीर्तनं वेदशास्त्रार्थज्ञानसिद्धये संसारे अक्षयसागरे प्रकृतितो गाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमै कामादिभङ्गाकुले नानाविभ्रदुभ्रमितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषये समुद्धर गुरो मामग्नरूपं सदा राघवेन्द्रगुरुस्तोत्रं यः पठेद्भक्तिपूर्वकं तस्य कुष्ठादिरोगाणां निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिः स्यादेडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद् भवेत्। यः पिबेत् जलमेतेन स्तोत्रेणैवाभिमन्त्रितं तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्वृन्दावनमासाद्य पङ्गुखञ्जोऽपि वा जनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतिः सजङ्घालो भवेदेव गुरुराजप्रसादतः। सोमसूर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादि पीडा तस्य न जायते। एतत् स्तोत्रं समुच्चार्य गुरो वृन्दावनान्तिके दीपसंयोचनाज्ञानं पुत्रलाभो भवेद् ध्रुवं परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनं सर्वाभीष्टप्रवृद्धिः स्यान्नात्र कार्यविचारणा राजचोरमहाव्याघ्र सर्पनक्रादिपीडनं न जायतेऽस्य स्तोत्रस्य प्रभावः नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वं स्मरन् यः पठेत् स्तोत्रं दिव्यमिदं सदा न हि भवेत् तस्यासुखं किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथ प्रसादोदयात् कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयास्योऽत्र हि इति श्रीराघवेन्द्रार्य गुरुराजप्रसादतः कृतं स्तोत्रमिदं पुण्यं श्रीमद्भिरपणाविधै पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे दुर्वादिध्वान्तरवये वैष्णवेन्दीवरेन्दवे श्रीराघवेन्द्र गुरवे नमो अत्यन्तदयालवे। महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं महाराज्यमाधिपत्यमयं सबन्धपर्यायस्य सार्वभौमः सार्वायुष आन्दाद परार्धाद। पृथिव्यै समुद्रपर्यन्ताय एकराळिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टार् मरुत्तस्यावसङ्ग्रहे आवीक्षितस्य कामप्रेर्विश्वे वासवासध इति एकदन्ताय विद्महे वक्रतुण्ड तन्नो दन्ते प्रचोदयात्। नारायणाय विद्महे वासुदेवाय धीमहि महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो राघवेन्द्र प्रचोदयात्। ॐ यो वैतां ब्रह्मणो वेद अमृतेन प्लुतां पुरीं तस्मै मज। ॐ रावदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि। छत्रं चामरं गीतं नृत्यं वाद्यं सर्वोपचारार्थे अक्षतान् समर्पयामि। राजाधिराजगुरुसार्मं गोविन्द गोविन्द श्री प्रह्लाद स्वामी गोविन्द गो वासुदेव हरि वासुदेव हरि वासुदेव हरि। ಎಲ್ಲ ಒಟ್ಟಿಗೆ ಮೂರು ಸಲ ಹೇಳೋಣ. ಪೂಜ್ಯಾಯ ರಾಘವೇಂದ್ರಾಯ ಸತ್ಯಧರ್ಮರತಾಯ ಚ ಭಜತಾಂ ಕಲ್ಪವೃಕ್ಷಾಯ ನಮತಾಂ ಕಾಮಧೇನವೇ ದುರ್ವಾದಿಧ್ವಾಂತರವಯೇ ವೈಷ್ಣವೇಂದೀವರೇಂದವೇ ಶ್ರೀರಾಘವೇಂದ್ರ ಗುರವೇ ನಮೋ ಅತ್ಯಂತದಯಾಲವೇ. ಮೂಕೋಪಿ ಯತ್ಪ್ರಸಾದೇನ ಮುಕುಂದಶಯನಾಯತೆ ರಾಜರಾಜ ಇತೇರ್ಯುಕ್ತೋ ರಾಘವೇಂದ್ರಂ ತಮಾಶ್ರಯೇ.